श्री परमात्मने नमः। अथ प्रथमोऽध्यायः अर्जुन विषादयोगः। ओम धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः। मामका पांडव जीवा किमकुर्वता संजया। दृष्ट्वा तु पांडवानीकं व्यूढं दुर्योधनस्तथा। आचार्यमुपसंगम्य राजा वचनमब्रवीत्। पश्येदां पांडुपुत्राणां आचार्यमहतीं च मूं। व्यूढं द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासा भीमार्जुन समायुधि। युधानो विराडच्च द्रुपदच्च महारथः। धृष्टकेतुश्चेकितानां काशीराजच्च वीर्यवान्। पुरुजकुन्दिभोजच्च चैवच्च नरपुङ्गवः। युधामन्युच्च विक्रान्ता उत्तमौजाच्च वीर्यवान्। सौभद्रो द्रौपदेया च सर्व एव महारथः। अस्माकं तु विशिष्टाये तन्निबोध द्विजोत्तम। नायका मम सैन्यस्य सञ्जार्तं तन् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च द्रुपश्च समितिञ्जयः। अश्वत्थामा विकर्णश्च सौमदत्तिष्ठते वजाम्। अन्ये च बहवः शूरा मदर्थे त्यक्तजीविता। नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं। पर्याप्तं द्विदमेदशां बलं भीमाभिरक्षितम्। अयनेषु च सर्वेषु यथा भाग्यमवस्थिता। भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जयेन हर्षं कुलुवृत्तः पितामहः। सिंहनादं विनद्योचैः शङ्गं दद्मो प्रतापवान्। ततः शङ्गा च भैर्यच्च पणवानगगोमुखाः। सह सर्वाभ्यनक्ष्यन्त शब्दस्तु मुलोभवत्। ततः श्वेतैर्हयायुक्ते महदिस्यन्दने स्थितौ। माधवः पाण्डवा चैव दिव्यौ शङ्खौ प्रदत्मधुः। पाञ्चजन्यं ऋषिकेशः देवदत्तं धनञ्जयः। पौण्ड्रं दत्मौ महाशङ्खं भीमकर्मा वृकोदरः। अनन्दविजयं राजा कुन्दीपुत्रो युधिष्ठिरः। नकुलः सह देवच्च सुघोषमणिपुष्पकौ। काश्यच्च परमेश्वासः शिखण्डी च महारथः। धृष्टद्युम्नो विराडच्च सात्यकिश्च पराजितः। द्रुपदो द्रौपदेया च सर्वश प्रतिविपते। सौभद्रच्च महाबाहुः शङ्गान् दद्मुः पृथक् पृथक्। सघोषोधार्तराष्ट्राणां हृदयां निर्धारयत्। नभच्च पृथिवीं चैव तुमुलो व्यनुनादयन्। अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपित्वजः। प्रवृत्ते शस्त्रसंवादे धनुरुभ्यम्य पाण्डवः। ऋषिकेशं तथा वाक्यम् इतमाहमहीपते। सेनयोरुभयोर्मध्ये रथं स्थापय मे च्युता। यावते तान्निरीक्षेऽहं योधुकामानवस्थितान्। कैर्मया सह योद्धव्यम् अस्मिन्दणसमुद्यमे। योष्यमानानवेक्षेऽहं य एतेऽत्र समागताः। धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकित्सा।
एवमुक्तो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरुनिति तत्र पश्यस्थितान् पार्थः पितृनथ पितामहान् आचार्यान् मातुलान् भ्रातृन् पुत्रान् पौत्रान् सहिंसता श्वशुरान् सुहृदच्छैव तेनयोरुभयोरपि तान् समीक्ष स कौन्देयः सर्वान् बन्धूनवस्थितान् कृपया परया विष्टो विहिदन्निदमब्रवीत् दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेबतु च शरीरे मे रोमहर्थच्च जायते गाण्ठीवं संस्तते हस्तात् त्वक्चेव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो न पश्यामि हत्वा स्वजनमाहवे न कांक्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे कांक्षितं नः राज्यं भोगा सुखानि च त इमेव स्थिता युद्धे प्राणं त्यक्त्वा धनानि च आचार्यः पितरः पुत्रा तथैव च पितामहः मातुलाः श्वशुराः पौत्रा स्यालाः सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि क्षतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेदौ किं नु महीकृते निहत्यथार्थदर्शनः का प्रीतिस्या जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानततायिनः तस्मानार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि गतं हत्वा सुखिनस्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न जेयमस्माभिः पापादस्मानि वर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनः धर्मे नष्टे कुलं कृष्णम् अधर्मोऽभिवत्युता अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टा सुवास्नेया जायते वर्णसङ्गरः सङ्गरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो हेष्यां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानां वर्णसङ्गरकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्मा च शाश्वताः उल्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुमा अहो बत महत्पापं कर्तुं व्यवसिदा वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः
ധാർത്തരാഷ്ട്രാരണേ ഹന്യുഹു തന്മേ ക്ഷേമതരം ഭവേത്. ർജുന സംഖ്യേ രഥോപസ്ഥ ഉപാവിശത് വിസൃജ്യ സശരം ചാപം ശോക സംവിഘ്നമാനസഃ. ഓം തത്സത് ഇതി ശ്രീമദ് ഭഗവദ്ഗീതാസു ഉപനിഷത്സു ബ്രഹ്മവിദ്യായാം യോഗശാസ്ത്രേ ശ്രീകൃഷ്ണാർജുന സംവാദേ അർജുന വിഷാദയോഗോ നാമ പ്രഥമോധ്യായ.